अथ श्रीललिता पञ्चरत्नम्। प्रातः स्मरामि ललितावदनारविन्दं, बिम्बाधरं हृतुलमौक्तिकशोभिनासम्, आकर्णदीर्घनयनं मणिकुण्डलाढ्यं, मन्दस्मितं मृगमदोज्ज्वलफालदेशम्। प्रातर्भजामि ललिताभुजकल्पवल्लीं, रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां, माणिक्यहेमवलयाङ्गदशोभमानां, पुण्ड्रेक्षुचापकुसुमेषु सृणीर्दधानाम्। प्रातर्नमामि ललिताचरणारविन्दं, भक्तेष्टदाननिरतं भवसिन्धुपोतं, पद्मासनादिसुरनायकपूजनीयं, पद्माङ्कुशध्वजः सुदर्शनलाञ्छनाढ्यम्। प्रातस्तुवे परशिवां ललितां भवानीं, त्रय्यन्तवेद्यविभवां करुणारवद्यां, विश्वस्य सृष्टिविलयस्थितिहेतुभूतां, विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम, कामेश्वरीति कमलेति महेश्वरीति, श्रीशाम्भवीति जगतां जननी परेति, वाग्देवतेति वचसा त्रिपुरेश्वरीति। यश्लोकपञ्चकमिदं ललिताम्बिकायाः, सौभाग्यदं सुललितं पठति प्रभाते, तस्मै ददाति ललिता झटिति प्रसन्ना, विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीललितापञ्चरत्नम्।